श्री संतान गोपाल स्तोत्रम्। ॐ अस्य श्री संतान गोपाल मन्त्रस्य श्री नारद ऋषिः, अनुष्टुप् छन्दः, श्री कृष्णो देवता, ग्लौं बीजं, नमः शक्तिः, पुत्रार्थे जपे विनियोगः। श्रीशं कमलपत्राक्षं देवकीनन्दनं हरिं सुतसम्प्राप्तये कृष्णं नमामि मधुसूदनं। नमाम्यहं वासुदेवं सुतसम्प्राप्तये हरिं यशोदाङ्कगतं बालं गोपालं नन्दनन्दनम्। अस्माकं पुत्रलाभाय गोविन्दं मुनिवन्दितं नमाम्यहं वासुदेवं देवकीनन्दनं सदा। गोपालं डिम्भकं वन्दे कमलापतिमच्युतं पुत्रसम्प्राप्तये कृष्णं नमामि यदुपुङ्गवं। पुत्रकामेष्टिफलदं कञ्जाक्षं कमलापतिं देवकीनन्दनं वन्दे सुतसम्प्राप्तये मम। पद्मापदे पद्मनेत्र पद्मनाभ जनार्दन देहि मे तनयं श्रीश वासुदेव जगत्पते। यशोदाङ्कगतं बालं गोविन्दं मुनिवन्दितम् अस्माकं पुत्रलाभाय नमामि श्रीशमच्युतं। श्रीपते देवदेवेश दीनार्तिहरणाच्युत गोविन्द मे सुतं देहि नमामि त्वां जनार्दनं। भक्तकामद गोविन्द भक्तं रक्ष शुभप्रदं देहि मे तनयं कृष्ण रुक्मणीवल्लभ प्रभु। रुक्मणीनाथ सर्वेश देहि मे तनयं सदा। भक्तमन्दार पद्माक्ष त्वामहं शरणं गतः। देवकीसुत गोविन्द वासुदेव जगत्पते देहि मे तनयं कृष्ण त्वामहं शरणं गतः। वासुदेव जगद्वन्द्य श्रीपते पुरुषोत्तम देहि मे तनयं कृष्ण त्वामहं शरणं गतः। कञ्जाक्षकमलानाथ परकारुणिकोत्तम देहि मे तनयं कृष्ण त्वामहं शरणं गतः। लक्ष्मीपदे पद्मनाभ मुकुन्द मुनिवन्दित देहि मे तनयं कृष्ण त्वामहं शरणं गतः। कार्यकारणरूपाय वासुदेवाय ते सदा नमामि पुत्रलाभार्थं सुखदाय बुधाय ते। राजीवनेत्र श्रीराम रावणारे हरे कवे तुभ्यं नमामि देवेश तनयं देहि मे हरे। अस्माकं पुत्रलाभाय भजामि त्वां जगत्पते देहि मे तनयं कृष्ण वासुदेव रमापते। श्रीमानिनी मानचोर गोपी वस्त्रापहारक देहि मे तनयं कृष्ण वासुदेव जगत्पते। अस्माकं पुत्रसम्प्राप्तिं कुरुष्व यदुनन्दन। रमापते वासुदेव मुकुन्द मुनिवन्दित वासुदेव सुतं देहि तनयं देहि माधव। पुत्रं मे देहि श्रीकृष्ण पुत्रं मे देहि श्रीकृष्ण वत्सं देहि महाप्रभु। डिम्भकं देहि श्रीकृष्ण आत्मजं देहि राघव भक्तमन्दार मे देहि तनयं नन्दनन्दन। नन्दनं देहि मे कृष्ण वासुदेव जगत्पते। कमलानाथ गोविन्द मुकुन्द मुनिवन्दित अन्यथा शरणं नास्ति त्वमेव शरणं मम। सुतं देहि श्रियं देहि श्रियं पुत्रं प्रदेहि मे। यशोदास्तन्यपानज्ञं। पिबन्तं यदुनन्दनं वन्देऽहं पुत्रलाभार्थं कपिलाक्षं हरिं सदा। नन्दनन्दन देवेश नन्दनं देहि मे प्रभु। रमापते वासुदेव श्रियं पुत्रं जगत्पते। पुत्रं श्रियं श्रियं पुत्रं पुत्रं मे देहि माधव। अस्माकं दीनवाक्यस्य अवधारय श्रीपते। गोपालडिम्भ गोविन्द वासुदेव रमापते। अस्माकं डिम्भकं देहि श्रियं देहि जगत्पते। मदवाञ्छितं फलं देहि देवकी नन्दनाच्युत। मम पुत्रार्थितं धन्यं कुरुस्व यदुनन्दन। याचेऽहं त्वां श्रियं पुत्रं देहि मे पुत्रसम्पदम्। भक्तिचिन्तामणि राम कल्पवृक्षमहाप्रभु। आत्मजं नन्दनं पुत्रं कुमारं डिम्भकं सुतम् अर्भकं तनयं देहि सदा मे रघुनन्दन। वन्दे सन्तानगोपालं माधवं भक्तकामदम्। अस्माकं पुत्रसम्प्राप्ति सदा गोविन्दमच्युतम्। ओङ्कारयुक्तं गोपालं श्रीयुक्तं यदुनन्दनं क्लींयुक्तं देवकी पुत्रं नमामि यदुनायकं। वासुदेव मुकुन्देश गोविन्द माधवाच्युत। देहि मे तनयं कृष्ण रमानाथ महाप्रभु। राजीवनेत्र गोविन्द कपिलाक्ष हरे प्रभु। समस्तकाम्यवरद देहि मे तनयं सदा। अब्ज पद्मनिभं पद्म वृन्दरूपं जगत्पते। देहि मे वरसत्पुत्रं रमानायक माधव। नन्दपालधरापाल गोविन्द यदुनन्दन। देहि मे तनयं कृष्ण रुक्मणी वल्लभ प्रभु। दासमन्दार गोविन्द मुकुन्द माधवाच्युत। गोपाल पुण्डरीकाक्ष देहि मे तनयं श्रियं। यदुनायक पद्मेश नन्द गोपवधूसुता। देहि मे तनयं कृष्ण श्रीधरः प्राणनायक। अस्माकं वाञ्छितं देहि देहि पुत्रं रमापते। भगवन् कृष्ण सर्वेश वासुदेव जगत्पते। रमा हृदय संभार सत्यभामा मनः प्रिय। देहि मे तनयं कृष्ण रुक्मणी वल्लभ प्रभु। चन्द्र सूर्याक्ष गोविन्द पुण्डरीकाक्ष माधव। अस्माकं भाग्य सत्पुत्रं देहि देव जगत्पते। कारुण्यरूप पद्माक्ष पद्मनाभ समर्चित। देहि मे तनयं कृष्ण देवकी नन्दनन्दन। देवकी सुत श्रीनाथ वासुदेव जगत्पते। समस्त काम फलद देहि मे तनयं सदा। भक्तमन्दार गम्भीर शङ्कराच्युत माधव। देहि मे तनयं गोप बालवत्सल श्रीपते। श्रीपते वासुदेवेश देवकी प्रियनन्दन। भक्तमन्दार मे देहि तनयं जगतां प्रभो। जगन्नाथ रमानाथ भूमिनाथ दयानिधे। वासुदेवेश सर्वेश देहि मे तनयं प्रभो। श्रीनाथ कमलपत्राक्ष वासुदेव जगत्पते। देहि मे तनयं कृष्ण त्वामहं शरणं गतः। दासमन्दार गोविन्द भक्तचिन्तामणि प्रभो। देहि मे तनयं कृष्ण त्वामहं शरणं गतः। गोविन्द पुण्डरीकाक्ष रमानाथ महाप्रभो। देहि मे तनयं कृष्ण त्वामहं शरणं गतः। श्रीनाथ कमलपत्राक्ष गोविन्द मधुसूदन। मत्पुत्रफलसिद्ध्यर्थं भजामि त्वां जनार्दन। स्तन्यं पिबन्तं जननी मुखाम्बुजं। विलोक्य मन्दस्मितमुज्ज्वलाङ्गं स्पृशन्तमन्यस्तनमङ्गुलीर्भिर्वन्दे यशोदाङ्गतं मुकुन्दं याचेऽहं पुत्रसन्तानं भवन्तं पद्मलोचनं देहि मे तनयं कृष्ण त्वामहं शरणं गतः। अस्माकं पुत्रसम्पत्तिश्चिन्तयामि जगत्पते शीघ्रं मे देहि दातव्यं भवतां मुनिवन्दिता। वासुदेव जगन्नाथ श्रीपते पुरुषोत्तम कुरु मां पुत्रदत्तं च कृष्णदेवेन्द्र पूजिता कुरु मां पुत्रदत्तं च यशोदा प्रियनन्दनं मह्यं च पुत्रसन्तानं दातव्यं भवता हरे। वासुदेव जगन्नाथ गोविन्द देवकीसुता देहि मे तनयं राम कौसल्या प्रियनन्दनं पद्मपत्राक्ष गोविन्द विष्णु वामन माधव देहि मे तनयं सीता प्राणनायक राघव। कञ्जाक्ष कृष्ण देवेन्द्र मण्डित मुनिवन्दिता लक्ष्मणाग्रज श्रीराम देहि मे तनयं सदा। देहि मे तनयं राम दशरथ प्रियनन्दन सीतानायक कञ्जाक्ष मुचुकुन्दवरप्रद विभीषणस्य या लङ्का प्रदत्ता भवता पुरा अस्माकं तत्प्रकारेण तनयं देहि माधव। भवदीयपदाम्भोजे चिन्तयामि निरन्तरं देहि मे तनयं सीता प्राणवल्लभ राघव। राम मत्काम्यवरद पुत्रोत्पत्तिफलप्रद देहि मे तनयं श्रीश कमलासनवन्दिता। राम राघव सीतेश लक्ष्मणानुज देहि मे भाग्यवत्पुत्रसन्तानं दशरथात्मज श्रीपते। देवकी गर्भसञ्जात यशोदा प्रियनन्दनं देहि मे तनयं राम कृष्ण गोपाल माधव। कृष्ण माधव गोविन्द वामनाच्युत शङ्कर देहि मे तनयं श्रीश गोपबालकनायक। गोपबाल महाधन्य गोविन्दाच्युत माधव देहि मे तनयं कृष्ण वासुदेव जगत्पते। दिशतु दिशतु पुत्रं देवकी नन्दनोऽयं दिशतु दिशतु शीघ्रं भाग्यवत्पुत्रलाभं दिशतु दिशतु श्रीशो राघवो रामचन्द्रो दिशतु दिशतु पुत्रं वंशविस्तारहेतु दीयतां वासुदेवेन तनयो मत्प्रियः सुतः। कुमारो नन्दनः सीता नायकेन सदा मम राम राघव गोविन्द देवकीसुत माधव देहि मे तनयं श्रीश गोपबालकनायक। राघव गोविन्द देवकी पुत्र माधव श्रीपते गोपबालकनायक श्रीकृष्ण मुझे पुत्र दीजिए। वंश विस्तारकं पुत्रं देहि मे मधुसूदना सुतं देहि त्वामहं शरणं गतः। अमाभीष्टसुतं देहि कंसारे माधवाच्युत सुतं देहि त्वामहं शरणं गतः। चन्द्रार्ककल्पपर्यन्तं तनयं देहि माधव सुतं देहि त्वामहं शरणं गतः। विद्यावन्तं बुद्धिमन्तं श्रीमन्तं तनयं सदा देहि मे तनयं कृष्ण देवकी नन्दन प्रभु। नमामि त्वां पद्मनेत्र सुतलाभाय कामदं मुकुन्दं पुण्डरीकाक्षं गोविन्दं मधुसूदनं। भगवन् कृष्ण गोविन्द सर्वकामफलप्रद देहि मे तनयं स्वामिस्त्वामहं शरणं गतः। स्वामिस्त्वं भगवन् राम कृष्ण माधव कामद देहि मे तनयं नित्यं त्वामहं शरणं गतः। तनयं देहि गोविन्द कञ्जाक्ष कमलापते सुतं देहि। त्वामहं शरणं गतः। पद्मपते पद्मनेत्र प्रद्युम्न जनक प्रभु सुतं देहि त्वामहं शरणं गतः। शङ्खचक्र गदा खड्ग सारङ्गपाणे रमापते देहि मे तनयं कृष्ण त्वामहं शरणं गतः। नारायण रमानाथ राजीवपत्रलोचन सुतं मे देहि देवेश पद्मपद्मानुवन्दिता। राम राघव गोविन्द देवकी वरनन्दन रुक्मणीनाथ सर्वेश नारदादिसुरार्चिता देवकीसुत गोविन्द वासुदेव जगत्पते देहि मे तनयं श्रीश गोपबालकनायक मुनिवन्दित गोविन्द रुक्मणी वल्लभ प्रभु देहि मे तनयं कृष्ण त्वामहं शरणं गतः। गोपिकार्जित पङ्गेज मकरानन्द सक्तमानसा देहि मे तनयं कृष्ण त्वामहं शरणं गतः। रमाहृदय पङ्गेज लोलमाधव कामदा ममाभीष्टसुतं देहि त्वामहं शरणं गतः। वासुदेव रमानाथ दासानां मङ्गलप्रदा देहि मे तनयं कृष्ण त्वामहं शरणं गतः। कल्याणप्रद गोविन्द मुरारे मुनिवन्दिता देहि मे तनयं कृष्ण त्वामहं शरणं गतः। पुत्रप्रद मुकुन्देश रुक्मणी वल्लभ प्रभु देहि मे तनयं कृष्ण त्वामहं शरणं गतः। पुण्डरीकाक्ष गोविन्द वासुदेव जगत्पते देहि मे तनयं कृष्ण त्वामहं शरणं गतः। दयानिधि वासुदेव मुकुन्द मुनिवन्दिता देहि मे तनयं कृष्ण त्वामहं शरणं गतः। पुत्रसम्पत्प्रदातारं गोविन्दं देवपूजितं वन्दामहे सदा कृष्णं पुत्रलाभप्रदायिनं। कारुण्यनिधे गोपी वल्लभाय मुरारये नमस्ते पुत्रलाभार्थं देहि मे तनयं विभो। नमस्तस्मै रमेशाय रुक्मणी वल्लभाय ते देहि मे तनयं श्रीश गोपबालकनायक। नमस्ते वासुदेवाय नित्यश्रीकामुकाय च पुत्रदाय च सर्पेन्द्र सायिने रङ्गसायिने रङ्गसायिन रमानाथ मङ्गलप्रद माधव देहि मे तनयं श्रीश गोपबालकनायक। दासस्य मे सुतं देहि दीनमन्दार राघव सुतं देहि पुत्रं देहि रमापते। यशोदातनयाभीष्ट पुत्रदानरतः सदा देहि मे तनयं कृष्ण त्वामहं शरणं गतः। मदिष्टदेव गोविन्द वासुदेव जनार्दन देहि मे तनयं कृष्ण त्वामहं शरणं गतः। नीतिमान् धनवान् पुत्रो विद्यावासप्रजायते भगवस्त्वत्कृपायाश्च वासुदेवेन्द्र पूजिता। यः पठेत् पुत्रशतकं सोऽपि सत्पुत्रवान् भवेत्। श्रीवासुदेव कथितं स्तोत्ररत्नं सुखाय च जपकाले पठे नित्यं पुत्रलाभं धनं श्रियम् ऐश्वर्यं राजसम्मानं सद्यो याति न संशयः। श्रीशं कमलपत्राक्षं देवकीनन्दनं हरिं सुतसम्प्राप्तये कृष्णं नमामि मधुसूदनं। नमाम्यहं वासुदेवं सुतसम्प्राप्तये हरिं यशोदाङ्कगतं बालं गोपालं नन्दनन्दनम्। अस्माकं पुत्रलाभाय गोविन्दं मुनिवन्दितं नमाम्यहं वासुदेवं देवकीनन्दनं सदा। गोपालं डिम्भकं वन्दे कमलापतिमच्युतम्। पुत्रसम्प्राप्तये कृष्णं नमामि यदुपुङ्गवं। पुत्रकामेष्टिफलदं कञ्जाक्षं कमलापतिं देवकीनन्दनं वन्दे सुत्सम्प्राप्तये मम। पद्मापदे पद्मनेत्र पद्मनाभ जनार्दन देहि मे तनयं श्रीश वासुदेव जगत्पदे। यशोदाङ्गगतं बालं गोविन्दं मुनिवन्दितम् अस्माकं पुत्रलाभाय नमामि श्रीशमच्युतं। श्रीपते देवदेवेश दीनार्तिहरणाच्युत गोविन्द मे सुतं देहि नमामि त्वां जनार्दनं। भक्तकामद गोविन्द भक्तं रक्ष शुभप्रदं देहि मे तनयं कृष्ण रुक्मणीवल्लभ प्रभु। रुक्मणीनाथ सर्वेश देहि मे तनयं सदा। भक्तमन्दार पद्माक्ष त्वामहं शरणं गतः। देवकीसुत गोविन्द वासुदेव जगत्पदे देहि मे तनयं कृष्ण त्वामहं शरणं गतः। वासुदेव जगद्वन्द्य श्रीपते पुरुषोत्तम देहि मे तनयं कृष्ण त्वामहं शरणं गतः। कञ्जाक्षकमलानाथ परकारुणिकोत्तम देहि मे तनयं कृष्ण त्वामहं शरणं गतः। लक्ष्मीपदे पद्मनाभ मुकुन्द मुनिवन्दित देहि मे तनयं कृष्ण त्वामहं शरणं गतः। कार्यकारणरूपाय वासुदेवाय ते सदा नमामि पुत्रलाभार्थं सुखदाय बुधाय ते। राजीवनेत्र श्रीराम रावणारे हरे कवे तुभ्यं नमामि देवेश तनयं देहि मे हरे। अस्माकं पुत्रलाभाय भजामि त्वां जगत्पते देहि मे तनयं कृष्ण वासुदेव रमापदे। श्रीमानिनी मानचोर गोपी वस्त्रापहारक देहि मे तनयं कृष्ण वासुदेव जगत्पते। अस्माकं पुत्रसम्प्राप्तिं कुरुष्व यदुनन्दन। रमापते वासुदेव मुकुन्द मुनिवन्दित वासुदेव सुतं देहि तनयं देहि माधव। पुत्रं मे देहि श्रीकृष्ण पुत्रं मे देहि श्रीकृष्ण वत्सं देहि महाप्रभु। डिम्भकं देहि श्रीकृष्ण आत्मजं देहि राघव। भक्तमन्दार मे देहि तनयं नन्दनन्दन। नन्दनं देहि मे कृष्ण वासुदेव जगत्पते। कमलानाथ गोविन्द मुकुन्द मुनिवन्दित अन्यथा शरणं नास्ति त्वमेव शरणं मम। सुतं देहि श्रियं देहि श्रियं पुत्रं प्रदेहि मे। यशोदास्तन्यपानज्ञं पिबन्तं यदुनन्दनं वन्देऽहं पुत्रलाभार्थं कपिलाक्षं हरिं सदा। नन्दनन्दन देवेश नन्दनं देहि मे प्रभु। रमापते वासुदेव श्रियं पुत्रं जगत्पते। पुत्रं श्रियं श्रियं पुत्रं पुत्रं मे देहि माधव। अस्माकं दीनवाक्यस्य अवधारय श्रीपते। गोपालडिम्भ गोविन्द वासुदेव रमापते अस्माकं डिम्भकं देहि श्रियं देहि जगत्पते। मदवाञ्छितं फलं देहि देवकीनन्दनाच्युत मम पुत्रार्थितं धन्यं कुरुष्व यदुनन्दन। याचेऽहं त्वां श्रियं पुत्रं देहि मे पुत्रसम्प्रदं। भक्तिचिन्तामणि राम कल्पवृक्षमहाप्रभु। आत्मजं नन्दनं पुत्रं कुमारं डिम्भकं सुतम् अर्भकं तनयं देहि सदा मे रघुनन्दन। वन्दे सन्तानगोपालं माधवं भक्तकामदम्। अस्माकं पुत्रसम्प्राप्ते सदा गोविन्दमच्युतम्। ओंकारयुक्तं गोपालं श्रीयुक्तं यदुनन्दनं क्लिङ्गयुक्तं देवकी पुत्रं नमामि यदुनायकम्। वासुदेव मुकुन्देश गोविन्द माधवाच्युत देहि मे तनयं कृष्ण रमानाथ महाप्रभु। राजीवनेत्र गोविन्द कपिलाक्ष हरे प्रभु। समस्तकाम्यवरद देहि मे तनयं सदा। अब्जपद्मनिभं पद्म वृन्दरूपं जगत्पदे देहि मे वरसत्पुत्रं रमानायक माधव। नन्दपालधरापाल गोविन्द यदुनन्दन देहि मे तनयं कृष्ण रुक्मणी वल्लभ प्रभु। दासमन्दार गोविन्द मुकुन्द माधवाच्युत गोपाल पुण्डरीकाक्ष देहि मे तनयं श्रियं। यदुनायक पद्मेश नन्दगोपवधूसुता देहि मे तनयं कृष्ण श्रीधरः प्राणनायक। अस्माकं वाञ्छितं देहि देहि पुत्रं रमापते। भगवन् कृष्ण सर्वेश वासुदेव जगत्पते। रमा हृदय संभार सत्यभामा मनः प्रिय देहि मे तनयं कृष्ण रुक्मणी वल्लभ प्रभु। चन्द्रसूर्याक्ष गोविन्द पुण्डरीकाक्ष माधव अस्माकं भाग्यसत्पुत्रं देहि देव जगत्पते। कारुण्यरूप पद्माक्ष पद्मनाभ समर्चित देहि मे तनयं कृष्ण देवकी नन्दनन्दन। देवकी सुत श्रीनाथ वासुदेव जगत्पते। समस्तकामफलद देहि मे तनयं सदा। भक्तमन्दार गम्भीर शङ्कराच्युत माधव देहि मे तनयं गोप बालवत्सल श्रीपते। श्रीपते वासुदेवेश देवकी प्रियनन्दन भक्तमन्दार मे देहि तनयं जगतां प्रभु। जगन्नाथ रमानाथ भूमिनाथ दयानिधे वासुदेवेश सर्वेश देहि मे तनयं प्रभु। श्रीनाथ कमलपत्राक्ष वासुदेव जगत्पते देहि मे तनयं कृष्ण त्वामहं शरणं गतः। दासमन्दार गोविन्द भक्तचिन्तामणे प्रभु देहि मे तनयं कृष्ण त्वामहं शरणं गतः। गोविन्द पुण्डरीकाक्ष रमानाथ महाप्रभु देहि मे तनयं कृष्ण त्वामहं शरणं गतः। श्रीनाथ कमलपत्राक्ष गोविन्द मधुसूदन मत्पुत्रफलसिद्ध्यर्थं भजामि त्वां जनार्दन। स्तन्यं पिबन्तं जननी मुखाम्बुजं विलोक्य मन्दस्मितमुज्ज्वलाङ्गं स्पृशन्तमन्यस्तनमङ्गुलीर्भिर्वन्दे यशोदां गतं मुकुन्दं। याचेऽहं पुत्रसन्तानं भवन्तं पद्मलोचनं देहि मे तनयं कृष्ण त्वामहं शरणं गतः। अस्माकं पुत्रसम्पत्तिश्चिन्तयामि जगत्पते शीघ्रं मे देहि दातव्यं भवतां मुनिवन्दिता। वासुदेव जगन्नाथ श्रीपते पुरुषोत्तम कुरु मां पुत्रदत्तां च कृष्णदेवेन्द्र पूजिता। कुरु मां पुत्रदत्तां च यशोदा प्रियनन्दनं मह्यं च पुत्रसन्तानं दातव्यं भवता हरे। वासुदेव जगन्नाथ गोविन्द देवकीसुता देहि मे तनयं राम कौसल्या प्रियनन्दनं। पद्मपत्राक्ष गोविन्द विष्णु वामन माधव देहि मे तनयं सीता प्राणनायक राघव। कञ्जाक्ष कृष्ण देवेन्द्र। मण्डितमुनिवन्दिता लक्ष्मणाग्रज श्रीराम देहि मे तनयं सदा देहि मे तनयं राम दशरथप्रियनन्दन सीतानायक कञ्जाक्ष मुचुकुन्दवरप्रद विभीषणस्य या लङ्का प्रदत्ता भवता पुरा अस्माकं तत्प्रकारेण तनयं देहि माधव भवदीयपदाम्भुजे चिन्तयामि निरन्तरं देहि मे तनयं सीता प्राणवल्लभ राघव। राम मत्काम्यवरद पुत्रोत्पत्तिफलप्रद देहि मे तनयं श्रीश कमलासनवन्दिता राम राघव सीतेश लक्ष्मणानुज देहि मे भाग्यवत्पुत्रसन्तानं दशरथात्मज श्रीपते देवकी गर्भसञ्जात यशोदा प्रियनन्दनं देहि मे तनयं राम कृष्णगोपाल माधव कृष्ण माधव गोविन्द वामनाच्युत शङ्कर देहि मे तनयं श्रीश गोपबालकनायक गोपबालमहाधन्य गोविन्दाच्युत माधव देहि मे तनयं कृष्ण वासुदेव जगत्पते। दिशतु दिशतु पुत्रं देवकी नन्दनूयं दिशतु दिशतु शीघ्रं भाग्यवत्पुत्रलाभं दिशतु दिशतु श्रीशु राघवो रामचन्द्रो दिशतु दिशतु पुत्रं वंशविस्तारहेतु दीयतां वासुदेवेन तनयो मत्प्रियः सुतः कुमारो नन्दनः सीता नायकेन सदा मम राम राघव गोविन्द देवकीसुत माधव देहि मे तनयं श्रीश गोपबालकनायक राघव गोविन्द देवकी पुत्र माधव श्रीपते गोपबालकनायक श्री कृष्ण मुझे पुत्र दीजिए वंश विस्तारकं पुत्रं देहि मे मधुसूदन सुतं देहि त्वामहं शरणं गतः अमाभीष्टसुतं देहि कंसारे माधवाच्युत सुतं देहि त्वामहं शरणं गतः चन्द्रार्ककल्पपर्यन्तं तनयं देहि माधव सुतं देहि त्वामहं शरणं गतः विद्यावन्तं बुद्धिमन्तं श्रीमन्तं तनयं सदा देहि मे तनयं कृष्ण देवकीनन्दन प्रभो नमामि त्वां पद्मनेत्र सुतलाभाय कामदं मुकुन्दं पुण्डरीकाक्षं गोविन्दं मधुसूदनं भगवन् कृष्ण गोविन्द सर्वकामफलप्रद देहि मे तनयं स्वामिस्त्वामहं शरणं गता स्वामिस्त्वं भगवन् राम कृष्ण माधव कामद देहि मे तनयं नित्यं त्वामहं शरणं गतः तनयं देहि गोविन्द कञ्जाक्ष कमलापते सुतं देहि त्वामहं शरणं गतः पद्मापते पद्मनेत्र प्रद्युम्न जनक प्रभु सुतं देहि त्वामहं शरणं गतः शङ्खचक्र गदा खड्ग सारङ्गपाणे रमापते देहि मे तनयं कृष्ण त्वामहं शरणं गतः नारायण रमानाथ राजीवपत्रलोचन सुतं मे देहि देवेश पद्म पद्मानुवन्दिता राम राघव गोविन्द देवकी वरनन्दन रुक्मणीनाथ सर्वेशा नारदादिसुरार्चिता देवकी सुत गोविन्द वासुदेव जगत्पते देहि मे तनयं श्रीश गोपबालकनायक मुनिवन्दित गोविन्द रुक्मणी वल्लभ प्रभु देहि मे तनयं कृष्ण त्वामहं शरणं गतः गोपिकार्जित पङ्गेज मकरानन्द सक्त मानसा देहि मे तनयं कृष्ण त्वामहं शरणं गतः। रमाहृदयपङ्गीज लोलमाधव कामद ममाभीष्टसुतं देहि त्वामहं शरणं गतः। वासुदेव रमानाथ दासानां मङ्गलप्रद देहि मे तनयं कृष्ण त्वामहं शरणं गतः। कल्याणप्रद गोविन्द मुरारे मुनिवन्दिता देहि मे तनयं कृष्ण त्वामहं शरणं गतः। पुत्रप्रद मुकुन्देश रुक्मणी वल्लभ प्रभु देहि मे तनयं कृष्ण त्वामहं शरणं गतः। पुण्डरीकाक्ष गोविन्द वासुदेव जगत्पते देहि मे तनयं कृष्ण त्वामहं शरणं गतः। दयानिधि वासुदेव मुकुन्द मुनिवन्दिता देहि मे तनयं कृष्ण त्वामहं शरणं गतः। पुत्रसम्पत्प्रदातारं गोविन्दं देवपूजितं वन्दामहे सदा कृष्णं पुत्रलाभप्रदायिनं। कारुण्यनिधे गोपी वल्लभाय मुरारये नमस्ते पुत्रलाभार्थं देहि मे तनयं विभो। नमस्तस्मै रमेशाय रुक्मणीवल्लभाय ते देहि मे तनयं श्रीश गोपबालकनायक। नमस्ते वासुदेवाय नित्यश्रीकामुकाय च पुत्रदाय च सर्पेन्द्र सायिने रङ्गसायिने रङ्गसायिन रमानाथ मङ्गलप्रद माधव देहि मे तनयं श्रीश गोपबालकनायक। दासस्य मे सुतं देहि दीनमन्दार राघव सुतं देहि सुतं देहि पुत्रं देहि रमापते। यशोदातनयाभीष्ट पुत्रदानरतः सदा देहि मे तनयं कृष्ण त्वामहं शरणं गतः। मदिष्टदेव गोविन्द वासुदेव जनार्दन देहि मे तनयं कृष्ण त्वामहं शरणं गतः। नीतिमान् धनवान् पुत्रो विद्यावासप्रजायते भगवस्त्वत्कृपायाश्च वासुदेवेन्द्र पूजिता। यः पठेत् पुत्रशतकं सोऽपि सत्पुत्रवान् भवेत्। श्रीवासुदेव कथितं स्तोत्ररत्नं सुखाय च जपकाले पठे नित्यं पुत्रलाभं धनं श्रियम् ऐश्वर्यं राजसम्मानं सद्यो याति न संशयः। श्रीशं कमलपत्राक्षं देवकीनन्दनं हरिं सुतसम्प्राप्तये कृष्णं नमामि मधुसूदनं। नमाम्यहं वासुदेवं सुतसम्प्राप्तये हरिं यशोदाङ्कगतं बालं गोपालं नन्दनन्दनम्। अस्माकं पुत्रलाभाय गोविन्दं मुनिवन्दितं नमाम्यहं वासुदेवं देवकीनन्दनं सदा। गोपालं डिम्भकं वन्दे कमलापतिमच्युतं पुत्रसम्प्राप्तये कृष्णं नमामि यदुपुङ्गवं। पुत्रकामेष्टिफलदं कञ्जाक्षं कमलापतिं देवकीनन्दनं वन्दे सुतसम्प्राप्तये मम। पद्मापदे पद्मनेत्र पद्मनाभ जनार्दन देहि मे तनयं श्रीश वासुदेव जगत्पदे। यशोदाङ्कगतं बालं गोविन्दं मुनिवन्दितम् अस्माकं पुत्रलाभाय नमामि श्रीशमच्युतं। श्रीपते देवदेवेश दीनार्ति हरणाच्युत गोविन्द मे सुतं देहि नमामि त्वां जनार्दनं। भक्तकामद गोविन्द भक्तं रक्ष शुभप्रदं देहि मे तनयं कृष्ण रुक्मणी वल्लभ प्रभु। रुक्मणीनाथ सर्वेश देहि मे तनयं सदा। भक्तमन्दार पद्माक्ष त्वामहं शरणं गतः। देवकीसुत गोविन्द वासुदेव जगत्पते। देहि मे तनयं कृष्ण त्वामहं शरणं गतः। वासुदेव जगद्वन्द्य श्रीपते पुरुषोत्तम। देहि मे तनयं कृष्ण त्वामहं शरणं गतः। कञ्जाक्षकमलानाथ परकारुणिकोत्तम। देहि मे तनयं कृष्ण त्वामहं शरणं गतः। लक्ष्मीपदे पद्मनाभ मुकुन्द मुनिवन्दित। देहि मे तनयं कृष्ण त्वामहं शरणं गतः। कार्यकारणरूपाय वासुदेवाय ते सदा। नमामि पुत्रलाभार्थं सुखदाय बुधाय ते। राजीवनेत्र श्रीराम रावणारे हरे कवे। तुभ्यं नमामि देवेश तनयं देहि मे हरे। अस्माकं पुत्रलाभाय भजामि त्वां जगत्पते। देहि मे तनयं कृष्ण वासुदेव रमापते। श्रीमानिनी मानचोर गोपी वस्त्रापहारक। देहि मे तनयं कृष्ण वासुदेव जगत्पते। अस्माकं पुत्रसम्प्राप्तिं कुरुष्व यदुनन्दन। रमापते वासुदेव मुकुन्द मुनिवन्दित। वासुदेव सुतं देहि तनयं देहि माधव। पुत्रं मे देहि श्रीकृष्ण, पुत्रं मे देहि श्रीकृष्ण, वत्सं देहि महाप्रभु। डिम्भकं देहि श्रीकृष्ण, आत्मजं देहि राघव। भक्तमन्दार मे देहि तनयं नन्दनन्दन। नन्दनं देहि मे कृष्ण वासुदेव जगत्पते। कमलानाथ गोविन्द मुकुन्द मुनिवन्दित। अन्यथा शरणं नास्ति त्वमेव शरणं मम। सुतं देहि श्रियं देहि श्रियं पुत्रं प्रदेहि मे। यशोदास्तन्यपानज्ञं पिबन्तं यदुनन्दनं वन्देऽहं पुत्रलाभार्थं कपिलाक्षं हरिं सदा। नन्दनन्दन देवेश नन्दनं देहि मे प्रभु। रमापते वासुदेव श्रियं पुत्रं जगत्पते। पुत्रं श्रियं श्रियं पुत्रं पुत्रं मे देहि माधव। अस्माकं दीनवाक्यस्य अवधारय श्रीपते। गोपालडिम्भ गोविन्द वासुदेव रमापते। अस्माकं डिम्भकं देहि श्रियं देहि जगत्पते। मदवाञ्छितं फलं देहि देवकी नन्दनाच्युत। मम पुत्रार्थितं धन्यं कुरुष्व यदुनन्दन। याचेऽहं त्वां श्रियं पुत्रं देहि मे पुत्रसम्पदम्। भक्तिचिन्तामणि राम कल्पवृक्षमहाप्रभु। आत्मजं नन्दनं पुत्रं कुमारं डिम्भकं सुतम्। अर्भकं तनयं देहि सदा मे रघुनन्दन। वन्दे सन्तानगोपालं माधवं भक्तकामदम्। अस्माकं पुत्रसम्प्राप्ति सदा गोविन्दमच्युतम्। ओङ्कारयुक्तं गोपालं श्रीयुक्तं यदुनन्दनं क्लींयुक्तं देवकी पुत्रं नमामि यदुनायकं। वासुदेव मुकुन्देश गोविन्द माधवाच्युत। देहि मे तनयं कृष्ण रमानाथ महाप्रभु। राजीवनेत्र गोविन्द कपिलाक्ष हरे प्रभु। समस्तकाम्यवरद देहि मे तनयं सदा। अब्जपद्मनिभं पद्मा वृन्दरूपं जगत्पदे। देहि मे वरसत्पुत्रं रमानायक माधव। नन्दपालधरापाल गोविन्द यदुनन्दन। देहि मे तनयं कृष्ण रुक्मणी वल्लभ प्रभु। दासमन्दार गोविन्द मुकुन्द माधवाच्युत। गोपाल पुण्डरीकाक्ष देहि मे तनयं श्रियम्। यदुनायकपद्मेश नन्दगोपवधूसुता देहि मे तनयं कृष्ण श्रीधरः प्राणनायक। अस्माकं वाञ्छितं देहि देहि पुत्रं रमापते। भगवन् कृष्ण सर्वेश वासुदेव जगत्पते। रमा हृदय संभार सत्यभामा मनः प्रिय देहि मे तनयं कृष्ण रुक्मणी वल्लभ प्रभु। चन्द्रसूर्याक्ष गोविन्द पुण्डरीकाक्ष माधव अस्माकं भाग्यसत्पुत्रं देहि देव जगत्पते। कारुण्यरूप पद्माक्ष पद्मनाभ समर्चित देहि मे तनयं कृष्ण देवकी नन्दनन्दन। देवकी सुत श्रीनाथ वासुदेव जगत्पते। समस्तकामफलद देहि मे तनयं सदा। भक्तमन्दार गम्भीर शङ्कराच्युत माधव देहि मे तनयं गोप बालवत्सल श्रीपते। श्रीपते वासुदेवेश देवकी प्रियनन्दन भक्तमन्दार मे देहि तनयं जगतां प्रभो। जगन्नाथ रमानाथ भूमिनाथ दयानिधे वासुदेवेश सर्वेश देहि मे तनयं प्रभो। श्रीनाथ कमलपत्राक्ष वासुदेव जगत्पते देहि मे तनयं कृष्ण त्वामहं शरणं गतः। दासमन्दार गोविन्द भक्तचिन्तामणे प्रभो देहि मे तनयं कृष्ण त्वामहं शरणं गतः। गोविन्द पुण्डरीकाक्ष रमानाथ महाप्रभो देहि मे तनयं कृष्ण त्वामहं शरणं गतः। श्रीनाथ कमलपत्राक्ष गोविन्द मधुसूदन मत्पुत्रफलसिद्ध्यर्थं भजामि त्वां जनार्दन। स्तन्यं पिबन्तं जननी मुखाम्बुजं विलोक्य मन्दस्मितमुज्ज्वलाङ्गं स्पृशन्तमन्यस्तनमङ्गुलीर्भिर्वन्दे यशोदां गतं मुकुन्दं। याचेऽहं पुत्रसन्तानं भवन्तं पद्मलोचनं देहि मे तनयं कृष्ण त्वामहं शरणं गतः। अस्माकं पुत्रसम्पत्तिश्चिन्तयामि जगत्पते शीघ्रं मे देहि दातव्यं भवतां मुनिवन्दिता। वासुदेव जगन्नाथ श्रीपते पुरुषोत्तम कुरु मां पुत्रदत्तं च कृष्णदेवेन्द्र पूजिता। कुरु मां पुत्रदत्तं च यशोदा प्रियनन्दनं मह्यं च पुत्रसन्तानं दातव्यं भवता हरे। वासुदेव जगन्नाथ गोविन्द देवकीसुता देहि मे तनयं राम कौसल्या प्रियनन्दनं। पद्मपत्राक्ष गोविन्द विष्णु वामन माधव देहि मे तनयं सीता प्राणनायक राघव। कञ्जाक्ष कृष्ण देवेन्द्र मण्डित मुनिवन्दिता लक्ष्मणाग्रज श्रीराम देहि मे तनयं सदा। देहि मे तनयं राम दशरथ प्रियनन्दन सीतानायक कञ्जाक्ष मुचुकुन्दवरप्रद विभीषणस्य या लङ्का प्रदत्ता भवता पुरा अस्माकं तत्प्रकारेण तनयं देहि माधव। भवदीयपदाम्भोजे चिन्तयामि निरन्तरं देहि मे तनयं सीता प्राणवल्लभ राघव। राम मत्काम्यवरद पुत्रोत्पत्तिफलप्रद देहि मे तनयं श्रीश कमलासनवन्दिता। राम राघव सीतेश लक्ष्मणानुज देहि मे भाग्यवत्पुत्रसन्तानं दशरथात्मज श्रीपते। देवकी गर्भसञ्जात यशोदा प्रियनन्दनं देहि मे तनयं राम कृष्ण गोपाल माधव। कृष्ण माधव गोविन्द वामनाच्युत शङ्कर। देहि मे तनयं श्रीश। गोपबालकनायक गोपबालमहाधन्य गोविन्दाच्युत माधव देहि मे तनयं कृष्ण वासुदेव जगत्पते। दिशतु दिशतु पुत्रं देविकी नन्दनूयं दिशतु दिशतु शीघ्रं भाग्यवत्पुत्रलाभं। दिशतु दिशतु श्रीशो राघवो रामचन्द्रो दिशतु दिशतु पुत्रं वंशविस्तारहेतु। दीयतां वासुदेवेन तनयो मत्प्रियः सुतः। कुमारो नन्दनः सीता नायकेन सदा मम। राम राघव गोविन्द देवकीसुत माधव देहि मे तनयं श्रीश गोपबालकनायक। राघव गोविन्द देवकी पुत्र माधव श्रीपते गोपबालकनायक श्री कृष्ण मुझे पुत्र दीजिए। वंश विस्तारकं पुत्रं देहि मे मधुसूदन। सुतं देहि सुतं देहि त्वामहं शरणं गतः। अमाभीष्टसुतं देहि कंसारे माधवाच्युत। सुतं देहि त्वामहं शरणं गतः। चन्द्रार्ककल्पपर्यन्तं तनयं देहि माधव। सुतं देहि त्वामहं शरणं गतः। विद्यावन्तं बुद्धिमन्तं श्रीमन्तं तनयं सदा देहि मे तनयं कृष्ण देवकी नन्दन प्रभो। नमामि त्वां पद्मनेत्र सुतलाभाय कामदं मुकुन्दं पुण्डरीकाक्षं गोविन्दं मधुसूदनं। भगवन् कृष्ण गोविन्द सर्वकामफलप्रद देहि मे तनयं स्वामिस्त्वामहं शरणं गतः। स्वामिस्त्वं भगवन् राम कृष्ण माधव कामद देहि मे तनयं नित्यं त्वामहं शरणं गतः। तनयं देहि गोविन्द कञ्जाक्षकमलापते। सुतं देहि त्वामहं शरणं गतः। पद्मापते पद्मनेत्र प्रद्युम्न जनक प्रभु सुतं देहि त्वामहं शरणं गतः। शङ्खचक्र गदा खड्ग सारङ्गपाणे रमापते देहि मे तनयं कृष्ण त्वामहं शरणं गतः। नारायण रमानाथ राजीवपत्रलोचन सुतं मे देहि देवेश पद्मपद्मानुवन्दिता। राम राघव गोविन्द देवकी वरनन्दन रुक्मणीनाथ सर्वेश नारदादिसुरार्चिता देवकी सुत गोविन्द वासुदेव जगत्पते देहि मे तनयं श्रीश गोपबालकनायक। मुनिवन्दित गोविन्द रुक्मणी वल्लभ प्रभु देहि मे तनयं कृष्ण त्वामहं शरणं गतः। गोपिकार्जित पङ्गेज मकरानन्द सक्तमानसा देहि मे तनयं कृष्ण त्वामहं शरणं गतः। रमाहृदय पङ्गेज लोलमाधव कामद ममाभीष्टसुतं देहि त्वामहं शरणं गतः। वासुदेव रमानाथ दासानां मङ्गलप्रद देहि मे तनयं कृष्ण त्वामहं शरणं गतः। कल्याणप्रद गोविन्द मुरारे मुनिवन्दिता देहि मे तनयं कृष्ण त्वामहं शरणं गतः। पुत्रप्रद मुकुन्देश रुक्मणी वल्लभ प्रभु देहि मे तनयं कृष्ण त्वामहं शरणं गतः। पुण्डरीकाक्ष गोविन्द वासुदेव जगत्पते देहि मे तनयं कृष्ण त्वामहं शरणं गतः। दयानिधि वासुदेव मुकुन्द मुनिवन्दिता देहि मे तनयं कृष्ण त्वामहं शरणं गतः। पुत्रसम्पत्प्रदातारं गोविन्दं देवपूजितं वन्दामहे सदा कृष्णं पुत्रलाभप्रदायिनं। कारुण्यनिधि गोपी। वल्लभाय मुरारै। नमस्ते पुत्रलाभार्थं देहि मे तनयं विभो। नमस्तस्मै रमेशाय रुक्मणीवल्लभाय ते। देहि मे तनयं श्रीश गोपबालकनायक। नमस्ते वासुदेवाय नित्यश्रीकामुकाय च। पुत्रदाय च सर्पेन्द्र सायिने रङ्गसायिने। रङ्गसायिन रमानाथ मङ्गलप्रद माधव। देहि मे तनयं श्रीश गोपबालकनायक। दासस्यै मे सुतं देहि दीनमन्दार राघव। सुतं देहि सुतं देहि पुत्रं देहि रमापते। यशोदातनयाभीष्ट पुत्रदानरतः सदा। देहि मे तनयं कृष्ण त्वामहं शरणं गतः। मदिष्टदेव गोविन्द वासुदेव जनार्दन। देहि मे तनयं कृष्ण त्वामहं शरणं गतः। नीतिमान् धनवान् पुत्रो विद्यावासप्रजायते। भगवस्त्वत्कृपायाश्च वासुदेवेन्द्र पूजिता। यः पठेत् पुत्रशतकं सोऽपि सत्पुत्रवान् भवेत्। श्रीवासुदेव कथितं स्तोत्ररत्नं सुखाय च। जपकाले पठे नित्यं पुत्रलाभं धनं श्रियम् ऐश्वर्यं राजसम्मानं सद्यो याति न संशयः। श्रीशं कमलपत्राक्षं देवकीनन्दनं हरिं सुतसम्प्राप्तये कृष्णं नमामि मधुसूदनं। नमाम्यहं वासुदेवं सुतसम्प्राप्तये हरिं। यशोदाङ्कगतं बालं गोपालं नन्दनन्दनम्। अस्माकं पुत्रलाभाय गोविन्दं मुनिवन्दितं। नमाम्यहं वासुदेवं देवकीनन्दनं सदा। गोपालं डिम्भकं वन्दे कमलापतिमच्युतं। पुत्रसम्प्राप्तये कृष्णं नमामि यदुपुङ्गवं। पुत्रकामेष्टिफलदं कञ्जाक्षं कमलापतिं। देवकीनन्दनं वन्दे सुतसम्प्राप्तये मम। पद्मापदे पद्मनेत्र पद्मनाभ जनार्दन। देहि मे तनयं श्रीश वासुदेव जगत्पते। यशोदाङ्कगतं बालं गोविन्दं मुनिवन्दितम्। अस्माकं पुत्रलाभाय नमामि श्रीशमच्युतं। श्रीपते देवदेवेश दीनार्ति हरणाच्युत। गोविन्द मे सुतं देहि नमामि त्वां जनार्दनं। भक्तकामद गोविन्द भक्तं रक्ष शुभप्रदं। देहि मे तनयं कृष्ण रुक्मणी वल्लभ प्रभु। रुक्मणीनाथ सर्वेश देहि मे तनयं सदा। भक्तमन्दार पद्माक्ष त्वामहं शरणं गतः। देवकीसुत गोविन्द वासुदेव जगत्पते। देहि मे तनयं कृष्ण त्वामहं शरणं गतः। वासुदेव जगद्वन्द्य श्रीपते पुरुषोत्तम। देहि मे तनयं कृष्ण त्वामहं शरणं गतः। कञ्जाक्षकमलानाथ परकारुणिकोत्तम। देहि मे तनयं कृष्ण त्वामहं शरणं गतः। लक्ष्मीपदे पद्मनाभ मुकुन्द मुनिवन्दिता। देहि मे तनयं कृष्ण त्वामहं शरणं गतः। कार्यकारणरूपाय वासुदेवाय ते सदा। नमामि पुत्रलाभार्थं सुखदाय बुधाय ते। राजीवनेत्र श्रीराम रावणारे हरे कवे। तुभ्यं नमामि देवेश तनयं देहि मे हरे। अस्माकं पुत्रलाभाय भजामि त्वां जगत्पते। देहि मे तनयं कृष्ण। वासुदेव रमापदे श्रीमानिनी मानचोरा गोपी वस्त्रापहारक देहि मे तनयं कृष्ण वासुदेव जगत्पते। अस्माकं पुत्र सम्प्राप्तिं कुरुष्व यदुनन्दन। रमापते वासुदेव मुकुन्द मुनिवन्दित वासुदेव सुतं देहि तनयं देहि माधव। पुत्रं मे देहि श्रीकृष्ण पुत्रं मे देहि श्रीकृष्ण वत्सं देहि महाप्रभु। डिम्भकं देहि श्रीकृष्ण आत्मजं देहि राघव। भक्तमन्दार मे देहि तनयं नन्दनन्दन। नन्दनं देहि मे कृष्ण वासुदेव जगत्पते। कमलानाथ गोविन्द मुकुन्द मुनिवन्दित अन्यथा शरणं नास्ति त्वमेव शरणं मम। सुतं देहि श्रियं देहि श्रियं पुत्रं प्रदेहि मे। यशोदास्तन्यपानज्ञं पिबन्तं यदुनन्दनं वन्देऽहं पुत्रलाभार्थं कपिलाक्षं हरिं सदा। नन्दनन्दन देवेश नन्दनं देहि मे प्रभु। रमापते वासुदेव श्रियं पुत्रं जगत्पते। पुत्रं श्रियं श्रियं पुत्रं पुत्रं मे देहि माधव। अस्माकं दीनवाक्यस्य अवधारय श्रीपते। गोपालडिम्भ गोविन्द वासुदेव रमापते अस्माकं डिम्भकं देहि श्रियं देहि जगत्पते। मदवाञ्छितं फलं देहि देवकी नन्दनाच्युत। मम पुत्रार्थितं धन्यं कुरुष्व यदुनन्दन। याचेऽहं त्वां श्रियं पुत्रं देहि मे पुत्रसम्पदं। भक्तिचिन्तामणि राम कल्पवृक्षमहाप्रभु। आत्मजं नन्दनं पुत्रं कुमारं डिम्भकं सुतम् अर्भकं तनयं देहि सदा मे यदुनन्दन। वन्दे सन्तानगोपालं माधवं भक्तकामदम्। अस्माकं पुत्रसम्प्राप्ति सदा गोविन्दमच्युतम्। ओङ्कारयुक्तं गोपालं श्रीयुक्तं यदुनन्दनं क्लींयुक्तं देवकी पुत्रं नमामि यदुनायकम्। वासुदेव मुकुन्देश गोविन्द माधवाच्युत देहि मे तनयं कृष्ण रमानाथ महाप्रभु। राजीवनेत्र गोविन्द कपिलाक्ष हरे प्रभु। समस्तकाम्यवरद देहि मे तनयं सदा। अब्ज पद्मनिभं पद्म वृन्दरूपं जगत्पते देहि मे वरसत्पुत्रं रमानायक माधव। नन्दपालधरापाल गोविन्द यदुनन्दन देहि मे तनयं कृष्ण रुक्मणी वल्लभ प्रभु। दासमन्दार गोविन्द मुकुन्द माधवाच्युत गोपाल पुण्डरीकाक्ष देहि मे तनयं श्रियं। यदुनायक पद्मेश नन्द गोपवधूसुता देहि मे तनयं कृष्ण श्रीधरः प्राणनायक। अस्माकं वाञ्छितं देहि देहि पुत्रं रमापते। भगवन् कृष्ण सर्वेश वासुदेव जगत्पते। रमा हृदय संभार सत्यभामा मनः प्रिय देहि मे तनयं कृष्ण रुक्मणी वल्लभ प्रभु। चन्द्रसूर्याक्ष गोविन्द पुण्डरीकाक्ष माधव अस्माकं भाग्यसत्पुत्रं देहि देव जगत्पते। कारुण्यरूप पद्माक्ष पद्मनाभ समर्चित देहि मे तनयं कृष्ण देवकी नन्दनन्दन। देवकी सुत श्रीनाथ वासुदेव जगत्पते। समस्तकामफलद देहि मे तनयं सदा। भक्तमन्दार गम्भीर शङ्कराच्युत माधव देहि मे तनयं गोप बालवत्सल श्रीपते। श्रीपते वासुदेवेश देवकी प्रियनन्दन भक्तमन्दार मे देहि तनयं जगतां प्रभो जगन्नाथ रमानाथ भूमिनाथ दयानिधे वासुदेवेश सर्वेश देहि मे तनयं प्रभो श्रीनाथ कमलपत्राक्ष वासुदेव जगत्पते देहि मे तनयं कृष्ण त्वामहं शरणं गतः। दासमन्दार गोविन्द भक्तचिन्तामणे प्रभो देहि मे तनयं कृष्ण त्वामहं शरणं गतः। गोविन्द पुण्डरीकाक्ष रमानाथ महाप्रभो देहि मे तनयं कृष्ण त्वामहं शरणं गतः। श्रीनाथ कमलपत्राक्ष गोविन्द मधुसूदन मत्पुत्रफलसिद्ध्यर्थं भजामि त्वां जनार्दन। स्तन्यं पिबन्तं जननी मुखाम्बुजं विलोक्य मन्दस्मितमुज्ज्वलाङ्गं स्पृशन्तमन्यस्तनमङ्गुलीर्भिर्वन्दे यशोदां गतं मुकुन्दं। याचेऽहं पुत्रसन्तानं भवन्तं पद्मलोचनं देहि मे तनयं कृष्ण त्वामहं शरणं गतः। अस्माकं पुत्रसम्पत्तिश्चिन्तयामि जगत्पते शीघ्रं मे देहि दातव्यं भवतां मुनिवन्दिता। वासुदेव जगन्नाथ श्रीपते पुरुषोत्तम कुरु मां पुत्रदत्तां च कृष्णदेवेन्द्र पूजिता कुरु मां पुत्रदत्तां च यशोदा प्रियनन्दनं मह्यं च पुत्रसन्तानं दातव्यं भवता हरे। वासुदेव जगन्नाथ गोविन्द देवकीसुता देहि मे तनयं राम कौसल्या प्रियनन्दनं। पद्मपत्राक्ष गोविन्द विष्णु वामन माधव देहि मे तनयं सीता प्राणनायक राघव। कञ्जाक्ष कृष्ण देवेन्द्र मण्डित मुनिवन्दिता लक्ष्मणाग्रज श्रीराम देहि मे तनयं सदा। देहि मे तनयं राम दशरथ प्रियनन्दन सीतानायक कञ्जाक्ष मुचुकुन्दवरप्रद विभीषणस्य या लङ्का प्रदत्ता भवता पुरा अस्माकं तत्प्रकारेण तनयं देहि माधव। भवदीयपदाम्भोजे चिन्तयामि निरन्तरं देहि मे तनयं सीता प्राणवल्लभ राघव। राम मत्काम्यवरद पुत्रोत्पत्तिफलप्रद देहि मे तनयं श्रीश कमलासनवन्दिता। राम राघव सीतेश लक्ष्मणानुज देहि मे भाग्यवत्पुत्रसन्तानं दशरथात्मज श्रीपते। देवकी गर्भसञ्जाता यशोदा प्रियनन्दनं देहि मे तनयं राम कृष्ण गोपाल माधव। कृष्ण माधव गोविन्द वामनाच्युत शङ्कर देहि मे तनयं श्रीश गोपबालकनायक। गोपबाल महाधन्य गोविन्दाच्युत माधव देहि मे तनयं कृष्ण वासुदेव जगत्पते। दिशतु दिशतु पुत्रं देवकी नन्दनूयं दिशतु दिशतु शीघ्रं भाग्यवत्पुत्रलाभं दिशतु दिशतु श्रीशु राघवो रामचन्द्रो दिशतु दिशतु पुत्रं वंशविस्तारहेतु। दीयतां वासुदेवेन तनयो मत्प्रियः सुतः कुमारो नन्दनः सीता नायकेन सदा मम। राम राघव गोविन्द देवकीसुत माधव देहि मे तनयं श्रीश गोपबालकनायक। राघव गोविन्द देवकी पुत्र माधव श्रीपते गोपबालकनायक श्री कृष्ण मुझे पुत्र दीजिए। वंश विस्तारकं पुत्रं देहि मे मधुसूदना सुतं देहि त्वामहं शरणं गतः। अमाभीष्टसुतां देहि कंसारे माधवाच्युत। सुतां देहि सुतां देहि त्वामहं शरणं गतः। चन्द्रार्ककल्पपर्यन्तं तनयं देहि माधव। सुतां देहि त्वामहं शरणं गतः। विद्यावन्तं बुद्धिमन्तं श्रीमन्तं तनयं सदा। देहि मे तनयं कृष्ण देवकीनन्दन प्रभो। नमामि त्वां पद्मनेत्र सुतलाभाय कामदं। मुकुन्दं पुण्डरीकाक्षं गोविन्दं मधुसूदनं। भगवन् कृष्ण गोविन्द सर्वकामफलप्रद। देहि मे तनयं स्वामिस्त्वामहं शरणं गतः। स्वामिस्त्वं भगवन् राम कृष्ण माधव कामद। देहि मे तनयं नित्यं त्वामहं शरणं गतः। तनयं देहि गोविन्द कञ्जाक्षकमलापते। सुतां देहि त्वामहं शरणं गतः। पद्मापते पद्मनेत्र प्रद्युम्नजनक प्रभु। सुतां देहि त्वामहं शरणं गतः। शङ्खचक्रगदा खड्ग सारङ्गपाणे रमापते। देहि मे तनयं कृष्ण त्वामहं शरणं गतः। नारायण रमानाथ राजीवपत्रलोचन। सुतं मे देहि देवेश पद्मपद्मानुवन्दिता। राम राघव गोविन्द देवकी वरनन्दन। रुक्मणीनाथ सर्वेश नारदादिसुरार्चिता। देवकी सुत गोविन्द वासुदेव जगत्पते। देहि मे तनयं श्रीश गोपबालकनायक। मुनिवन्दित गोविन्द रुक्मणी वल्लभ प्रभु। देहि मे तनयं कृष्ण त्वामहं शरणं गतः। गोपिकार्जित पङ्गेज मकरानन्दसक्तमानसा। देहि मे तनयं कृष्ण त्वामहं शरणं गतः। रमाहृदय पङ्गेज लोलमाधव कामद। ममाभीष्टसुतां देहि त्वामहं शरणं गतः। वासुदेव रमानाथ दासानां मङ्गलप्रद। देहि मे तनयं कृष्ण त्वामहं शरणं गतः। कल्याणप्रद गोविन्द मुरारे मुनिवन्दिता। देहि मे तनयं कृष्ण त्वामहं शरणं गतः। पुत्रप्रद मुकुन्देश रुक्मणी वल्लभ प्रभु। देहि मे तनयं कृष्ण त्वामहं शरणं गतः। पुण्डरीकाक्ष गोविन्द वासुदेव जगत्पते। देहि मे तनयं कृष्ण त्वामहं शरणं गतः। दयानिधि वासुदेव मुकुन्द मुनिवन्दिता। देहि मे तनयं कृष्ण त्वामहं शरणं गतः। पुत्रसम्पत्प्रदातारं गोविन्दं देवपूजितं। वन्दामहे सदा कृष्णं पुत्रलाभप्रदायिनं। कारुण्यनिधे गोपी वल्लभाय मुरारये। नमस्ते पुत्रलाभार्थं देहि मे तनयं विभो। नमस्तस्मै रमेशाय रुक्मणीवल्लभाय ते। देहि मे तनयं श्रीश गोपबालकनायक। नमस्ते वासुदेवाय नित्यश्रीकामुकाय च। पुत्रदाय च सर्पेन्द्र सायिने रङ्गसायिने। रङ्गसायिन रमानाथ मङ्गलप्रद माधव। देहि मे तनयं श्रीश गोपबालकनायक। दासस्य मे सुतां देहि दीनमन्दार राघव। सुतां देहि पुत्रां देहि रमापते। यशोदातनयाभीष्ट पुत्रदानरतः सदा। देहि मे तनयं कृष्ण त्वामहं शरणं गतः। मदिष्टदेव गोविन्द वासुदेव जनार्दन। देहि मे तनयं कृष्ण त्वामहं शरणं गतः। नीतिमान् धनवान् पुत्रो विद्यावासप्रजायते। भगवस्त्वत्कृपायाश्च वासुदेवेन्द्र पूजिता। यः पठेत् पुत्रशतकं सोऽपि सत्पुत्रवान् भवेत्। श्रीवासुदेव कथितं स्तोत्ररत्नं सुखाय च। जपकाले पठे नित्यं पुत्रलाभं धनं श्रियम् ऐश्वर्यं राजसम्मानं सद्यो याति न संशयः।